चतुर्भिः श्रीकण्ठै शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशन् वसुतलकलाश्रित्रिवलया त्रिरेखाभिः सार्धं तव चरणकोणाः परिणताः। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चिः प्रभृतयः। यदा लोकौत्सुक्या अमरललनायान्ति मनसा तपोभिर्दुष्प्रापा अपि गिरिशसायुज्य पदवीम्। नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः। गलद्वे निबन्धाः कुचकलशविस्रस्तशिचयाः हठात्रुड्यत्काञ्चो विगलितदुकूला युवतयः। शितौ षट्पञ्चाशा द्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टि चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन् मनसि च चतुष्षष्टिरिति मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम्। शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राना स्फटिकघुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीराद्राक्षा मधुरिमधुरीनः पनितयः।